श्री आदिशंकराचार्य विरचित श्री गंगा स्तोत्र देवी सुरेश्वरी भगवती गंगे त्रिभुवन तारिणी तरल तरंगे देवी सुरेश्वरी भगवती गंगे त्रिभुवन तारिणी तरल तरंगे शंकरमौली विहारी निविमले मम मम ते रास्ताम तव पदकमले भागीरधि सुकदायिनी माता तव जल महिमा निगमे ख्यात नाहं जाने तव महिमानं पाहि कृपामयि मामज्ञानम् हरिपदपाद्यतरङ्गिणि गङ्गे हिमविदुमुक्ताधवळतरङ्गे मम दुष्कृतिभारं कुरु कृपया भवसागरपारम् तव जलममलं येन निपीतं परमपदं खलु तेन मातर्गङ्गे त्वयि यो भक्तः किल तं द्रष्टुं नयमः शक्तः पतितो पतितोद्धारिणि पावनि गङ्गे खण्डितगिरिवरमण्डितभङ्गे भीष्मजननि हे मुनिवरकन्ये पतितनिवारिणि त्रिभुवनधन्ये कल्पलताव फलदां लोके प्रणमति स्वाम न पततिशोक पारा वरिणि विहरिणि गंगे युवती तरला पांगे तव चेन्मा स्त्रोत्र स्ना पुनरपि जठरे सोपि न जाता नरकनिवारिणि नि जाह्नवि गङ्गे कलुषविनाशिनि महिमोत्तुङ्गे पुनरसदङ्गे पुण्यतरङ्गे जय जय जाह्नविकरुणापाङ्गे इन्द्रमकुटमणिराजितचरणे सुखदे शुभदे भृत्यशरण्ये रोगं शोकं तापं पापं हरमे भगवति कलापम् त्रिभुवनसारे वसुदाहारे त्वमसि गतिर्मम खलु संसारे अलकानन्दे परमानन्दे कुरु करुणामयिकातरवन्दे तव तट निकटे यस्य निवासः खलु वैकुण्ठे तस्य निवासः वरमिह मे रे खमठो मीना किं वा तीरे शरटः क्षीनः अधवास पचो मलिनो दीनः तव नहि दूरे नुपतिकुलिनः भो भुवनेश्वरी पुण्ये धन्य देवी द्रवमयि मुनिवर कन्ये गंगा स्तवमिव ममलं नित्यं पठति नरो यः स जयति सत्यम् येषां हृदये गंगा भक्तिः तेषां भवति सदा सुखमुक्तिः मधुरा मधुराकान्ता पञ्चटिकाभिः परमानन्दकलितललिताभिः गङ्गास्तोत्र गङ्गास्तोत्रमिदं भवसारं सारं वाञ्छितफलदं विमलं सारम् शङ्कररचितं पठति सुखिस्तव इति च समाप्तः शङ्कररचितं पठति सुखिस्तव इति च समाप्तः पठति सुखिस्तव इति च समाप्तः Jaya jaya gange, jaya hara gange. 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 Jaya jaya gange, jaya hara gange.